व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। भवन्तः यथा जानन्ति साम्प्रतं तृतीयाध्यायस्य तृतीयपादस्य विचारः चलति। अद्य पूर्वं कर्मव्यतिहारे णच् स्त्रियाम् इति सूत्रस्य व्याख्यानं भवति। तत्र आदौ काशिका दृष्ट्या विचारः वर्तते। अत्र कर्मव्यतिहारे इति सूत्रे कर्मव्यतिहारेण स्त्रियाम् इति सूत्रे कर्म शब्दस्य कः अर्थः इति जिज्ञासायां काशिकाकारः वदति कर्म क्रिया, अर्थात कर्म शब्देन अत्र कर्तृसीतमं कर्म इति यत् कर्म पदं वर्तते संज्ञावाचकं तन्न गृह्यते, अपितु क्रियते इति कर्म अत्र क्रियावाचकः यः कर्म शब्दः स गृह्यते। व्यतिकर्मणः व्यतिहारः इति कर्म व्यतिहारः। व्यतिहार शब्दस्य अर्थः भवति परस्परं करणं व्यतिहारः। असाधारणं कारणं करणम् इति भवन्तः सर्वे जानन्ति एव। एवं कर्म व्यतिहारे गम्यमाने धातोः णच् प्रत्ययः भवति तदा स्त्रियाम्, अर्थात् स्त्रीलिङ्गवाच्ये यत् तत्र यः शब्दः णजन्तः सिद्ध्यति स स्त्रीप्रत्ययान्तः स्यात्। तच्च भावे, किन्तु सः णच् प्रत्ययः भावे भवति, भावेऽपि भवति अथ च अत्र स्त्रीलिङ्गे भवति। यतोहि स्त्रियाम् इक्तिन् इति सूत्रस्य विषये अयं प्रत्ययः कथितः वर्तते इति कृत्वा एवं भूता स्थितिः तस्य वर्तते स्त्रियाम् इत्युक्ते। णच् इत्यत्र यः चकारः वर्तते अत्र विशेषणार्थः भवति णचः स्त्रियाम् अय् इति, यतोहि अय् प्रत्ययः भवति तन्न भवेत् इति कृत्वा अत्र व्यावक्रोशी व्यावलेखी व्यावहासी इति वर्तते। विपूर्वक आङ्पूर्वक अपूर्वक कृश धातु अत्र णच् प्रत्ययः णित्वा तत्र ङीत् कृते सति व्यावक्रोशी व्यावलेखी व्यावहासी इति भवति। अवक्रोशी अवलेखी इत्यत्र गुणः भवति, व्यावहासी इत्यत्र अदुग्धा इत्यनेन वृद्धिर्भवति। स्त्रियाम् इति किम्? अत्र व्यतिपाकः वर्तते। अत्र स्त्रियाम् इत्युक्ते अत्र भावे एव अत्र घञ् प्रत्ययः वर्तते। अयं पुल्लिङ्गः भवति इति कृत्वा अत्रापि न भवेत् इति कृत्वा अत्र स्त्रियाम् इत्युक्तं वर्तते। बाधक विषयेऽपि क्वचित् इष्यते, यत्र बाधकः कश्चन वर्तते तत्रापि अयं णच् प्रत्ययः इष्यते कर्मव्यतिहारे गम्यमाने। यथा व्यावचोरी व्यावचर्ची, अत्र वि आङ् पूर्वक अपूर्वक चुर धातोः अत्र णच् प्रत्ययः ङीप् तदनन्तरं ङीप्, एवं वि पूर्वक आङ् पूर्वक अपूर्वक चर्च धातोः अत्र व्यावचर्च इति भवति। किन्तु कुत्रापि न भवति। अत्र व्यावचोरी इत्यत्र ण्याशस्रन्थो इति युचः प्राप्तिः भवति। तम बधाय
इक्तनः प्राप्ति तस्यापि अयम् अबाधः अणस् प्रत्ययः भवति। येन प्राप्ति न्यायेन इक्तनः अपि अबाधत्वात् बाधते। अतः अत्र अणच् प्रत्ययः भवति। व्यतीक्षा व्यतीह वर्तते, व्यातिक्षी भवति। अत्र व्यतीक्षा व्यतीह इत्यत्र गुरोशहल इति सूत्रेण अत्र गुरोशहलः इति सूत्रेण अत्र अप्रत्ययः भवति। अत्र एतस्य प्राप्तिर्न भवति। बाधक विषय क्वचित् इष्यते इत्येव उक्तं वर्तते। इह न भवति। व्यतीक्षा व्यतीह इति व्यात्युक्षि इति भवति। एतद् वैचित्र्यं कथं लभ्यते? अर्थात् एकत्र भवति एकत्र न भवति। उच्यते अत्र कृत्यल्युटो बहुलम् इति बहुलग्रहणात् अत्र बहुलग्रहणस्य अनुवृत्तिर्भवति। तेन बाहुल्कात् एतस्य सूत्रस्य प्रवृत्तिर्भवति। अतः अनयोः सिद्धिर्जायते इति काशिकाकारेण अत्र व्याख्यातं वर्तते। भाष्यकारः अत्र स्त्रीग्रहण विषये पूर्वं जिज्ञासां प्रकटयति। स्त्रीग्रहणं किमर्थम्? तत्समाधानं तदेव कर्मव्यतिहारी स्त्रीग्रहणं व्यतिपाकार्थं कर्मव्यतिहारी स्त्रीग्रहणम् अतएव क्रियते यदि व्यतिपाकः इति रूपस्य सिद्धिः स्यात्, अन्यथा अत्रापि अणस् प्रत्यये सति स्त्रीत्व विवक्षायां तत्र भिन्नं स्वरूपं तस्य स्यात्। अतः अत्र व्यतिपाकः इत्यस्य सिद्ध्यर्थं वर्तते। अतः भाष्यकारः कथयति इयमाभूत् व्यतिपाकः वर्तते। तो पुल्लिंगे भावे मा भूत इत्यर्थः। अत्र पुल्लिंग विषये भावे मा भूत इति एतदर्थम् अत्र स्त्रीग्रहणं कृतं वर्तते। अथ किमर्थं पृथक् ग्रहणम् इति सूत्रस्य सूत्रस्य पृथक्तया ग्रहणं किमर्थं वर्तते? उच्यते पृथक् ग्रहणं बाधक बाधनार्थं, यथा व्यावचोरी व्यावचर्ची इत्यर्थं च। अतएव अत्र भाष्यकारः एतस्य पृथक् ग्रहणं बाधक बाधनार्थं व्यावचोरी व्यावचर्च्यर्थम् इति विषये अत्र इति वार्तिकं तत्र व्याख्याति। पृथक् ग्रहणं क्रियते किं प्रयोजनं? बाधक बाधनार्थं। ये तस्य बाधकः तद्बाधनार्थं। किं प्रयोजनं? व्यावचोरी व्यावचर्ची व्यावचोरी व्यावचर्च्यर्थम्। कथम अत्र बाधकः? अत्र वस्तुतः व्यावचोरी इत्यत्र न्यासस्रन्थो इच् इति सूत्रेण अत्र युच् प्रत्ययः प्राप्नोति। तस्य बाधः इक्तिर् भवति। तस्यापि अववादनार्थम् अत्र णस् प्रत्ययः। अतएव वासरूप विधिना तत्कार्यं भवति। अन्येषां तद्बाधानां पृथक् पाठेन पूर्वषेधकल्पनाया बाधकः भवति। अतएव अत्र व्यतीक्षा इत्यस्यापि सिद्धिर्जायते। एवं रूपेण तत्र उद्योतकारेण पृथक्तया प्रतिपादितं वर्तते। अतएव अत्र दूषणतया कथयति तत्र व्यतीक्षादिषु दोषः। यदा इत्थं स्यात् तर्हि व्यतीक्षा इति रूपं न स्यात्। तत्र व्यतीक्षादिषु दोषः स्यात्। व्यतीक्षा वर्तते, व्यतीहा वर्तते। यतो हि अत्र गुरोशहलः इति सूत्रेण अकारस्य प्राप्तिर्भवति। तदवादत्वात् तत्र इक्तिनः अपि अवादत्वात् प्रबाध्य अत्र गुरोशहलः इति सूत्रेण व्यतीक्षा व्यतीह इत्यत्र विपूर्वक अतिपूर्वक ईक्षदर्शने धातोः ईह चेष्टामिति धातोः अत्र गुरोशहलः इति सूत्रेण अप्रत्ययकृते सति अत्र अ इति प्रत्ययस्य बाधा न भवति। अनयोः सिद्धिर्जायते। कथं सिद्धिर् स्यात्? सिद्धं तु प्रकृते स्त्रीग्रहणेन णज् ग्रहणं णिज् ग्रहणं च। यथा पूर्वम् उक्तम् आसीत् यत् कृत्यलुटो बहुलम् इति सूत्रात् बहुलग्रहणात् एतस्य सिद्धिर्भवितुमर्हति। तथैव अत्रापि बोध्यम्। अत्र सिद्धं तु प्रकृते स्त्रीग्रहणेन णज् ग्रहणं णिज् ग्रहणं च। सिद्धमेतत् कथं? प्रकृते एव स्त्रीग्रहणे अयं योगः कर्तव्यः। प्रकृते एव स्त्रीग्रहणे अयं योगः कर्तव्यः। कुत्र? स्त्रियाम् इत्यत्र कर्मव्यतिहारिणस्ततो णिचः कर्मव्यति एवं तत्र भवति। अत्र
यद्यपि अत्र काचन शंका अत्र आयाति यत् व्यावकृष्टिः अत्र क्विन्न प्राप्नोति व्यात्युक्षि इति न सिद्ध्यति। तस्मिन् विषये भाष्यकारः तदेव असमाधानं तत्र वदति यत् कृत्यलुटो बहुलग्रहणात् यथेष्टलाभः अर्थात् यस्य यस्य शब्दस्य सिद्धिः अपेक्षिता वर्तते तस्य सिद्धिः बाहुल्यग्रहणात् सिद्धं भवति। एवं रूपेण एतत् सूत्रस्यापि व्याख्यानं भाष्ये विहितम्। अग्रे सूत्रं वर्तते अभिविधौ भाव इनुण। अभिविधौ भाव इनुण इति सूत्रस्य कः अर्थः इति तावत् विचार्यते काशिका दृष्ट्या। अभिविधि इत्यस्य अर्थः अत्र वर्तते अभिव्याप्तिः तथा उक्तमपि वर्तते यत् तत्सहिता अविधि तेन विना मर्यादा। अत्र सीम प्रदेशस्य विषये अत्र अविधि इति शब्दस्य मर्यादा इति शब्दस्य च प्रयोगः भवति। अत्र तथैव अविधि अर्थात् तत्र सीमस्थानं तत्र अभिव्याप्य इति तस्य अर्थः भवति अविधौ इत्यस्य। क्रियागुणाभ्यां कास्नेन सम्बन्धः क्रियया तत्र गुणेन च कास्येन तत्सम्बन्धः भवति। अविधौ गम्यमाने धातोः भावे इनोड़ प्रत्ययः भवति। सांकोटिनं सांराविणं सांद्राविणम् इति एते प्रयोगः अत्र वर्तते। अत्र सांकोटिनम् इति सांराविणम् इति सांद्राविणम् इति अत्र एवं भूताः एते प्रयोगाः अत्र प्रत्ययाः वर्तन्ते। अत्र इनोड़ प्रत्यय कृते सति येषां सिद्धिर्जायते। अविधौ इति किं संकोटः संरावः संद्रावः अत्र अविधि अविध्यर्थाभावात् अत्र घञ् प्रत्ययः भवति इनोड़ प्रत्ययः न भवति। भावे इति वर्तमाने पुनः भावग्रहणं वा स्वरूप निराधः। अत्र सूत्रे भावे इत्यस्य यदाधिकारः चलति तर्हि अभिविधौ भाव इनोड़ इत्यत्र भाव इति ग्रहणस्य किं प्रयोजनम्? काशिकाकारः व्याख्याति भाव इति वर्तमाने पुनः भावग्रहणं वासरूप रूप निरासार्थम् अर्थात् वासरूप स्त्रियां सूत्रस्य अत्र प्रवृत्तिर्न भवति तेन घञ् न भवति। लुटा तु समावेशः इष्यते लुटः समावेशः भवति संकूटनं वर्तते तत्कथं कृत्य लुटो बहुनीति बहुलग्रहणात्। इत्थम् एतस्य व्याख्यानं काशिकाकारेण विहितम्। वयं तत्र भाष्यग्रन्थं पश्यामः। भावग्रह तत्र अत्रापि अविधौ इनुड् इति सूत्रस्य भाष्ये भाष्यकारः भावग्रहणं किमर्थम् इत्येव पूर्वं जिज्ञासते। भाव इति किम्? द्वयोरपि प्रकृते शब्द शक्ति स्वाभावात् अत्र भाव इव इनुड् भविष्यति इति मत्वा भावग्रहणम् इति विषये प्रश्नः भवति। भाष्यकारः अत्र समाददाति भाव अभिविधौ भावग्रहण नपुंसके क्तादि निवृत्त्यर्थम्। अविधौ भावग्रहणे यत् क्रियते कृतं वर्तते तत् नपुंसके क्ता नपुंसके भावे क्ता इति क्तस्य क्ता प्रत्ययस्य निवृत्त्यर्थं वर्तते। नपुंसकलिंगे भावे क्तादयो मा भूवन् क्तादयः प्रत्ययः न भवन्ति इति कृत्वा एवं अत्र भावग्रहणं कृतं वर्तते। पुनः तथैव प्रश्नः भवति एतस्मिन् सूत्रेऽपि अथ किमर्थं पृथग्ग्रहणम् इति सूत्रस्य पृथग्ग्रहणं किमर्थं वर्तते? अत्रापि तथैव उत्तरमस्ति। पृथग्ग्रहणं बाधकबाधनार्थं पृथग्ग्रहणं क्रियते। बाधकबाधनार्थं ये तस्य बाधकाः तद्बाधनार्थं। ये तस्य बाधकाः इत्युक्ते तस्य बाधकाः खलर्थाः तस्य बाधकः अयं प्रत्ययः इत्युक्तं वर्तते। किन्तु लुटः बाधा अत्रापि न भवति। न तु लुटः बाधनं नेष्यते सांकूटनम् इति प्रयोगः अत्र जायते। अग्रे तत्र सूत्रं भवति एरच्। एरच् इति सूत्रस्य तत्र अर्थः काशिकाकारेण क्रियते यत् भावे अकर्तरि च कारके अर्थात भावे इत्यस्यापि अनुवृत्तिर्भवति अकर्तरि च कारके इत्यस्यापि अनुवृत्तिर्भवति। कृत्य लिटो बहुलम
इति यावत् एतेषु अनयोः तत्र अनुवृत्तिः वर्तते इति कृत्वा अत्रापि अनुवृत्तिः। एतस्य सूत्रस्य अर्थः भवति इवर्णान्तात् धातोः भावे अकर्तृचकारके संज्ञायाम् अच प्रत्ययः भवति। अयम् अच प्रत्ययः घञ् प्रत्ययस्य अपवादः भवति। अत्र चकारः किमर्थः वर्तते? चकारः विशेषणार्थः, अर्थात् अन्तः थात् थाथ घञ् ता जवित्रकाणाम् इति सूत्रेण अत्र अन्तोदात्त विधानार्थम् अत्र वर्तते। चयः अयः जयः क्षयः चीचने धातोः अच प्रत्यय कृते चय इति, इणगतौ धातोः अय इति, जी जय धातोः जय इति, क्षीक्षय धातोः क्षयः इति। अग्रे तत्र वार्तिकं भवति अज विधौ भयादीनाम् उसंख्यानं नपुंसके तत्तानिवृत्त्यर्थम्। अत्र यथा भयं वर्षम्, अत्र अज विषये भयादीनाम् उसंख्यानम् अर्थात् भय इत्यादि विषये एतस्य प्रवृत्तिर्न भवति। तेन नपुंसके अक्तादिनिवृत्त्यर्थम् अपि वर्तते इत्थं व्याख्यातम्। अग्रे वार्तिकम् अत्र काशिकाकारः प्रस्तौति जव सवौ छन्दसि। जव जवः सवः इति अच प्रत्यान्तौ एतौ शब्दौ निपात्येते। उर्वो रस्तु मे जवः पंचौदनः सवः इति प्रयोगः, वैदिकः प्रयोगः ततः वर्तते। एतस्य विषये भाष्यकारः कथं व्याख्यानं वदति तावत् पश्यामः। पूर्वम् अज विधौ भयस्योपसंख्यानम् इत्येव वार्तिकं प्रस्तौति। यच्च वार्तिकं काशिका ग्रन्थे अस्माभिः पठितम्। अज विधौ भयस्य उपसंख्यानं कर्तव्य। अज विधौ भयस्य उपसंख्यान अर्थात भयम् इति शब्दोपि सिद्ध्यति। एवं अत्यल्पमिति उच्यते भयादीनाम् इति वक्तव्यम्। अर्थात भयस्योपसंख्यानम् इति न केवलं कथनीयम् अपितु भयादीनाम् इति कथनीयम्। तेन भयम् इत्यपि स्यात् वर्षम् इत्यपि स्यात्, अनयोः अपि सिद्धिः स्यात्। प्रश्नः भवति किं प्रयोजनम्? उच्यते नपुंसके अक्तादि निवृत्तिरर्थ। नपुंसकले अक्तादेः निवृत्तिर नपुंसके लिंगे भावे अक्तादयः ये प्राप्नुवन्ति ते मा भूवन एतदर्थम् अत्र अक्तादि निवृत्त्यर्थम् अत्र अद्विधौ भयस्य संख्यानम् इति उच्यते। अग्रे तत्र वार्तिकं भवति कल्प्यादिभ्यः प्रतिषेधः। अत्र कल्पः अर्थः मंत्रः इत्यादीनां कृते अत्र प्रतिषेधः वक्तव्यः। अर्थात् अत्र अच प्रत्ययः न भवति इत्यर्थः। कल्पः अर्थः मंत्रः इति। अग्रे जव सवौ छन्दसि, जव सवौ छन्दसि वक्तव्यौ। ऊर्वोरस्तु मे जवः अयं मे पंचौदनः सवः। अत्र निपातनात् अनयोः सिद्धिर्भवति। अज विधि अत्र यद्यपि अप इत्यस्य प्राप्तिर्वर्तते तस्तं प्रवाद्य अत्र अच प्रत्ययः भवति। स्वरे तत्र विशेषः भवति। अच प्रत्ययान्तस्य तस्य भिन्नं स्वरं वर्तते। यतोहि यः अप्रत्ययान्तः सः आद्युदात्तः भवति, यः अच प्रत्ययान्तः सः अन्तोदात्तः भवति इति नियमः वर्तते। ग्रह व्री द्रि निश्चि गमश्च इति सूत्रम्। एतस्य सूत्रस्य कः अर्थः? भाष्यकारः कथम् एतस्य अर्थं प्रस्तौति तावत् पूर्वं पश्यामः। काशिकाकारः कथयति ग्रह धातु, व्री धातु, द्रि धातु, निस् पूर्वक ची धातु, गम धातु एभ्यः धातुभ्यः अप्रत्ययः भवति। अत्र हृदोरपि इति सूत्रात् तत्र अप इत्यस्य अनुवृत्तिर्जायते। अयम् अप्रत्ययः घय प्रत्ययस्य अपवादः भवति। यथा निश्चिनोतेस्तु अचः अपवादः, किन्तु निस् पूर्वक ची धातुः अत्र एरच सूत्रेण अच प्रत्ययस्य प्राप्ति तस्य अपवादः भवति। अयम् अप्रत्ययः। तेन गृह्यते इति ग्रहः, व्रियते इति वरः, द्रियते इति धरः, निश्चीयते इति निश्चयः, गम्यते इति गमः। निश्चिग्रहणम् अत्र स्वरार्थं वर्तते। अत्र भिन्नः स्वरः स्यात्। यतोहि अप्रत्यय कृते सति अयम् आद्युदात्तः भवति, अच प्रत्यय कृते सति अन्तोदात्तः भवति। वशिरण्यो रूपसंख्यानम्। वशः रणः अनयोः अपि उपसंख्यानं कर्तव्यम्। अर्थात् अत्रापि अप्रत्ययः भवति। घयर्थे कविधानं स्नापाव्यधिहन युध्यर्थम्। एतद् वार्तिकं वर्तते। एतद् वार्तिकं कथयति
घय अर्थे क प्रत्ययस्यापि स्था धातो स्ना धातो पा धातो व्यथ धातो हन धातो युध धातो भवति तेन प्रतिष्ठन्ते अस्मिन् इति प्रस्थः पर्वतस्य प्रश्नाति अस्मिन् इति प्रश्नः प्रपिबत्यस्वाम इति प्रपा आविध्यन्ति तेन आविधा विहन्यते अस्मिन् इति विघ्नः आयुधते अनेन इति आयुधम् एवं एतानि रूपाणि अत्र दत्तानि सन्ति अनेन सूत्रेण क प्रत्यये सति येषां सिद्धिर्जायते। अत्र भाष्यकारः एतस्य व्याख्यानं कुर्वन् कथयति किमर्थं निष्पूर्वात् चिनोते अविधीयते। तात्पर्यम् इत्थमस्ति निष्पूर्वकात् ची धातोः अच् प्रत्ययो वा भवतु अप्रत्ययो वा भवति तत्र रूपे कश्चन भेदः नास्ति। प्रयोगस्य यादृशं स्वरूपम् अच् प्रत्यये सति सिद्ध्यति तदेव स्वरूपम् अपि प्रत्यये कृतेपि सिद्ध्यति। फलतः अत्र यदा न कश्चन दोषः तर्हि अच् एव स्यात्। कथम अप्रत्ययः उच्यते न हि अस्ति विशेषः निर्वचनेतो अपो वा अचो वा तदेव रूपम स एव अस्य स्वरः। तर्हि कथम अत्र पृथक्तया निश्चि इत्यस्य ग्रहणं सूत्रीकृतं वर्तते। भाष्यकारः कथयति एवं नास्ति न सिद्ध्यति। हस्तादाने चौरस्ते इति घय प्राप्नोति तद्बाधनार्थम्। हस्तादाने चौरस्ते इस सूत्र घय प्रत्यय से प्राप्तिर्भवति तद्बाधनार्थम् अत्र एतस्मिन् सूत्रे निश्चित्यस्य ग्रहणं कृतं वर्तते। अग्रे तत्र भाष्यकारः समादधाति एतत्सूत्रं पठति अतः उत्तरं पठति अविधौ निश्चिग्रहणम् अनर्थकं स्तेयस्य घय विधौ प्रतिषेधः। अविधौ निश्चिग्रहणम् अनर्थकम्। अविधौ निश्चिग्रहणम् अनर्थकम् किं कारणं स्तेयस्य घय विधौ प्रतिषेधः अर्थात स्तेयस्य घय विधौ प्रतिषेधः भवति। स्तेयस्य घय विधौ प्रतिषेधः उच्यते। निष्पूर्वात् चिनोतो हि स्तेये अत्र हस्तादाने विषये तत्र क प्रत्ययस्य विधानं न भवति। अतः अत्र कृतं वर्तते। अस्तेयार्थं तर्हि इदं वक्तव्यं निष्पूर्वात् चिनोतो अस्तेये अप्यथा स्यात् इत्यपि कश्चन प्रयोजन विशेषः अत्र दत्तः वर्तते। तस्य विषये भाष्यकारः कथयति वार्तिकारेण सह स्तेयार्थम् इति चेत् न अनिष्टत्वात्। स्तेयार्थम् अस्तेयार्थम् इति भवान् कथयति तन्न कथनीयं। किं कारणम् अनिष्टत्वात् तस्मिन् अर्थे अयं प्रयोगः अनिष्टः भवति इत्यर्थः। न निष्पूर्वात् चिनेतो अस्तेये अप इष्यते। अस्तेय अर्थे अप्रत्ययस्य विधानं निष्पूर्वात् ची धातुः न भवति इत्यर्थः। तर्हि किं तर्हि अर्थात् कः प्रत्ययः तत्र विधीयते घय एव इष्यते अर्थात् घय प्रत्ययः एव भवति इति तात्पर्यम्। एवं तर्हि सिद्धे सति यत् निपूर्वात् चिनोतेः अपं शास्ति तेन आचार्यः ज्ञापयति यत् अन्तः थाथय ताजवित्रकाणाम् अनेन सूत्रेण अत्र पूर्व तत्र थाथय स्वरः भवति तन्निष्पूरः चिनेतोर्न भवति। किमेतस्य ज्ञापने निश्चयः एष स्वरः सिद्धः भवति। अर्थात् मध्योदात्तं भवति कृत्स्वरेण अनेन सूत्रेण। अर्थात् तत्र किं जायते उपोत्तमं भवति। उपोत्तमत्वेन तत्र तस्य मध्योदात्तत्वं सिद्ध्यति। अग्रे तत्र वार्तिकं भवति वशिरण्योश्चोपसंख्यानं। वशिरण्यो अर्थात् वश धातोः रण धातोः अपि संख्यानं कर्तव्यं। सवशं सैन्धवं धनञ्जयं रणे रणे एवं रूपेण अत्र एतौ प्रयोगौ अपि अप्रत्यान्तौ साधितौ वर्तेते। घयर्थे कविधानं स्ना स्था स्ना पा व्यधिहनि युध्यर्थ। घयर्थ विषये अर्थात घयर्थे भावे क प्रत्ययस्य विधानं भवति।
केभ्यः भवति स्था धातु स्ना धातु पा धातु व्यथ धातु हर धातु युध धातु स्ना व्या पा व्यध हन युध एतेभ्यः धातुभ्यः घयर्थे क प्रत्ययस्य विधानं भवति तेन स्था धातोः प्रतिष्ठन्ते अस्मिन् धान्यानि इति प्रस्थ प्रस्थे हिमवतः श्रृंगे एवं रूपेण अत्र प्रयोगः जायते स्ना धातोः प्रश्नान्ति अस्मिन् इति प्रश्नः एवं पा धातोः प्रपिबन्ति अस्याम् इति प्रपा व्यध धातोः आविध्यन्ति तेन आविधः एवं हन धातु विघ्नन्ति अस्मिन् मनांस इति विघ्नः युध धातु आयुध्यन्ते तेन इति आयुधम् एवं रूपेण सर्वत्र अत्र क प्रत्ययस्य विधानं जायते। अग्रे तत्र सूत्रं भवति स्तम्भे काच स्तम्भे काच इति सूत्रस्य तावत् व्याख्यानं काशिकाकारः विदधाति यत अत्र एतस्मिन् सूत्रे पूर्वम् एवं ज्ञातव्यं वर्तते यत एवम् अस्ति यत्र हनश्च वधः इति सूत्रेण अत्र हनः इत्यस्य अनुवृत्तिर्जायते एवं करणे इत्यस्यापि अनुवृत्तिर्भवति एवमस्ति अत्र तेन अत्र तत्र करणे यो विद्रुषु इति सूत्रात् तत्र करणे इत्यस्य हनश्च वधः इति सूत्रेण हनः इत्यस्य अनुवृत्तिर्भवति तेन एतत् सूत्रस्य अर्थः संजायते स्तंभ शब्दे उपपदे करणे कारके हन धातोः कः प्रत्ययः भवति यतो हि चकारः स्तंभे क च इति लिखितं चकारात् अत्र अप् प्रत्ययो भवति किन्तु एकं तत्र यदा अप् प्रत्ययः भवति तदा हन इत्यस्थाने घन इति आदेशः भवति अतएव स्तंभः हन्यते इति स्तभ्नखः स्तभ्नखः स्तंभघ्नः इति भवति स्तंभघनः इत्यपि भवति एवं रूपेण अत्र एतौ प्रयोगौ अत्र अपहन्यते अनेन इति अपघनः इति जायते एवं स्तंभघनः तो स्तंभः हन्यते अनेन इति स्तंभघनः स्तंभघनः इति रूपद्वयम् स्त्रियां स्तंभघना स्तंभघना इष्यते स्त्रीलिंगे एवं रूपेण एतद्वार्तिकं करणे इति अत्रापि करणे भवत्यर्थः स्तंभघातः यदा न भवति तीन ता प्रत्यय स्तंभघातः इति भवति एतस्य सूत्रस्य व्याख्यानं विदधाति भाष्यकारः कस्मात् अयं क विधीयते अर्थात अत्र क विधानस्य आवश्यकता का वर्तते कथम अत्र क प्रत्ययस्य विधानम् अत्र भवति स्तंभ धातु अत्र स्तंभ पूर्व स्तंभे उपदे हन धातु कस्मात् अयं कः विधीयते हन्तेरित्ययः अर्थात हन धातोरेव भवति तद हन्ति ग्रहणं कर्तव्यं तर्हि स्तंभे काच यतो हि सामान्यं सूत्रं वर्तते स्तंभे उपदे धातु इत्यस्य अनुवृत्तिर्वा धातु इत्यधिकारात् स्तंभे उपदे धातोः क प्रत्ययः भवति चकारात् अप्रत्ययस्य इति एतस्य अर्थः स्यात् अतः प्रश्नः भवति कस्मात् अयं कः विधीयते अर्थात् कश्चन धातु विशेषो वा सामान्यो वा धातुः इति कार्यं भवति उच्यते हन्तेरित्य हन् धातुः तद्धन्ति ग्रहणं कर्तव्यं न कर्तव्यं प्रकृतमनुवर्तते क्व प्रकृतं हनश्च वधः यथा पूर्वस्माभियुक्तं हनश्च वधः इति सूत्रात् अत्र हन् इत्यस्य अनुवृत्तिर्भवति तद्वै अनेकेन निपातेन व्यवच्छिन्नं न शक्यम् अनुवर्तितम् अर्थात अनेकेन निपातेन व्यवच्छिन्नम् अनेकेन तत्र घनांतर घन प्रवण प्रघाण
उद्घन अपघन इत्यादि रूपेण अनेके प्रयोगाः एतस्य समागताः तो तेषां तत्र सिद्धिः सञ्जाता पुनः अत्र हनः इत्यस्य अनुवृत्तिर्न भवितुमर्हेत् उच्यते नैतानि निपातानि एतानि निपातानि न सन्ति अपितु हन्तेः एते आदेशाः सन्ति तथा आदेशे सति एवं भूतानि रूपाणि एतस्य सिद्ध्यन्ति एवं अत्र विचारः भवति घनः इति अत्र घनः इत्युक्ते घनस्वरः इति भवति नहीं एवं तत्र यद्यादेशः घनस्वरः न सिद्ध्यति घनः इति यदि आदेशाः सन्ति घनस्वरः न सिद्ध्यति घनः इत्यनेन तो घन इति शब्दस्य अर्थः भवति अन्तोदात्तम् घनस्वरः न सिद्ध्यति अन्तोदात्तत्वं न सिद्ध्यति यतो हि अप प्रत्यय विधानेन तत्र आद्युदात्तता स्यात् अतएव अत्र अयं प्रश्नः सञ्जातः भवतु नाम यदा एवम् अस्ति तर्हि एतानि निपातनानि भवन्तु सन्तु तर्हि निपातनानि ननु चोक्तं तद्वै अनेकेन निपातनेन व्यवच्छिन्नं न शक्यम् अनुवर्तयितुम् इति भवतः कथनं वर्तते पुनः कथं भवान् कथयति एतानि निपातनानि एव सन्तु इति तस्मिन् विषये तत्र भाष्यकारः कथयति सम्बन्धम् अनुवर्तिष्यते अत्र सम्बन्धस्यापि अनुवर्तनं भवति अथवा पुनः सन्तु आदेशः अथवा पुनः सन्तु आदेशः भवन्तु तत्र पुनः सः प्रश्नः स्मारितः ननु चोक्तं स्वरः न सिद्ध्यति उच्यते नैष दोषः अत्र दोषः नास्ति कथम् अकारान्ता आदेशः एते आदेशाः भवन्ति अकारान्तः भवन्ति अकारान्तत्वात् तेषाम् अन्तोदात्तत्वं सिद्ध्यति तत्र अतो लोपे कृते उदात्त निवृत्ति स्वरेण अपः उदात्तत्वम् अत्र सिद्ध्यति एवं अत्र विचारः सञ्जातः पुनः प्रश्नः भवति अथ यदा इशीकया स्तम्भः हन्यते कथं तत्र भवितव्यम् कथम् अत्र एतस्य रूपं स्यात् एतस्य समाधानं विषये तत्र अनेके पक्षाः उपस्थापिताः भाष्यकारेण तत्र केचित् कथयन्ति स्तब्धना स्तम्भघ्न इति रूपं भविष्यति कप्रत्यय रूपं तस्य सर्वापादत्वात् स्यात् इत्यर्थः केचन कथयन्ति स्तम्भः इति रूपं स्यात् अत्र ऊत् यूत् जूत् सात् हेति कीर्तयश्च इति निपातनात् एतस्य सिद्धिः स्यात् केचन कथयन्ति स्तम्भहननी इति भवितव्यम् यतो हि अत्र युच प्रत्यय तत्र अजभ्याम स्त्री खलना स्त्रिया खलनौ विप्रतिषेधे अत्र अत्र स्तंभ हननी ल्युट् प्रत्ययः स्यात् यतो हि अच् प्रत्यय अप्रत्ययाभ्याम स्त्री प्रत्ययः खलार्थक प्रत्ययः अन इत्यादि ल्युट् प्रत्ययः तो ल्युट् प्रत्यय सति अत्र स्तंभ हननी इति भवति एवं रूपेण एतस्यापि समाधानं भाष्यकारेण विहितम् अत्र विचारः अग्रेपि वर्तते किन्तु तस्य सः विचारः भिन्नतया वर्तते इति कृत्वा अत्र ब्रह्मते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।